ओम श्रीगुरुभ्यो नमः। हरि ओम। प्राक्तत्प्राजां यः नियमः नैयायिकैः प्रतिपादितः आख्यातोपात्तसङ्ख्या यत्र अन्वेति तत्रैव भावनायाः प्रन्वयः। तादृशनियमस्य आख्यातलक्ष्ये कर्तर्येव अन्वयमादायापि उपपादनं कर्तुं शक्यते इति निरूपितं। प्रथमान्तार्थे अन्वयः भवति इति नास्ति। आख्यातलक्ष्ये कर्तरि एव तत्र आख्यातोपात्तायाः सङ्ख्यायाः अन्वयः, भावनायाः अपि तत्रैव अन्वयः इत्येवम् अंशः तत्र निरूपितः। वस्तुतः इदं मीमांसकानां नेष्यते। एवम् अंशः निरूपितः। इदानीं तार्किकमतेन कार्यकारणभावं निष्कर्ष्य तत्र अनुपपत्तिप्रदर्शनं क्रियते किञ्च इत्येवं। यत् पूर्वमुक्तं किञ्च इति किमर्थम् आरब्धमिति चेत् यः अंशः पूर्वं निरूपितः तद् मीमांसकानाम् अभिप्रेतं वा इति चेत् नाभिप्रेतम्। युष्माभिरेव न स्वीक्रियते, मीमांसकैरेव न स्वीक्रियते, तर्हि मत्कृते भवता कथमेवं वक्तुं शक्यते? आख्यातलक्ष्ये कर्तरि आख्यातोपात्तायाः सङ्ख्यायाः अन्वयः मीमांसकेनापि न स्वीक्रियते, तर्हि मत्पक्षे भवता कथं वक्तुं शक्यते इत्येवम् इति एकः दोषः वक्तुं शक्यते। अस्तु, भवन्मते मम मते तथा नास्ति। तत्र भावप्रधानमाख्यातमित्यादि स्मृत्यनुरोधेन मीमांसकमते भावनायाः प्राधान्यम् अङ्गीकार्यं, ततः सति कर्तरि अन्वयः नास्ति इत्यादि उच्यते चेत् नैयायिकेन तु तथा नाङ्गीक्रियते। अतः तत्र आख्यातलक्ष्ये कर्तरि उभयोः अन्वयः भवतु इति चेत् पुनः नैयायिकेन कर्तरिलक्षणम् एव न स्वीक्रियते। तत्र कर्ता नाम कृतिमान्, कृतिः आख्यातेन बुध्यते, कृतिमान् प्रातिपदिकेन चैत्रः बुध्यते। नाम तादृशवस्तुतः यः कृत्याश्रयः, तयोः यः सम्बन्धः कृतिमत्वं सः संसर्गविधना भवति, आकाङ्क्षमर्यादना बुध्यते। तर्हि पुनः कर्तरि लक्षण अङ्गीकर्तव्येति निर्बन्धः नास्ति। तत्र लः कर्मणि च भावे च आकर्मकेभ्यः इति सूत्रं भवतु नाम, परन्तु तस्य अन्यथापि अर्थवर्णनं कर्तुं शक्यते। तु लक्षणाङ्गीकर्तव्य इति निर्बन्धः नास्ति अस्माभिः। आख्यातस्य कर्तरिलक्षणम् एव न स्वीक्रियते इत्यपि सः ब्रूयात्। अथवा इदानीम् एकपदोपात्तानाम् एकमुख्यविशेष्यकत्वम् औत्सर्गिकम् इत्येवम् उक्तम्। एकपदोपात्तानाम् एकविशेष्यकत्वम् औत्सर्गिकम्। अयमपि निर्बन्धः नास्ति। एतादृशन्यायेन एककार्यकारणभावकल्पना लाघवानुरोधेन च तत्र अन्वयः भवता उक्तः। अयं न्यायः औत्सर्गिकः एव अस्ति, यतोहि तत्र विभक्त्या एकत्वं संख्या लिङ्गं संख्याकारकमित्येतत् त्रितयं बुध्यते पशुना इत्यादिषु स्थलेषु। तत्र नैयायिकमते एकपदोपात्तानाम् एतेषां त्रयाणां संख्याकारकाणां त्रयाणाम् अर्थानाम् एकविशेष्यकत्वमिति निर्बन्धः नास्ति। लिङ्गसङ्ख्ये प्रातिपदिके अन्विते भवतः कारकं तु धात्वर्थे अन्वयं प्राप्नोति। तर्हि एकपदोपात्तानाम् एकविशेष्यकत्वम् औत्सर्गिकमिति नियमः सार्वत्रिको नास्ति। तर्हि अत्रापि मया न स्वीक्रियते। एककार्यकारणभावकल्पना लाघवानुरोधेन च इत्युक्तम्। इदानीम् नाम तत्र बुद्धानां सर्वेषाम् अर्थानां तत्र एकस्मिन्नेव अन्वयः उच्यते चेत् एककार्यकारणभावकल्पना लाघवं भवति इति। तर्हि तथैव उच्यते अस्माभिः सङ्ख्या एवञ्च कृतिः उभयोः अपि प्रथमान्तार्थे अन्वयः उच्यते। तर्हि तत्रापि तदादायापि एककार्यकारणभावः इति उपपादनं कर्तुं शक्यते एव। कालस्तु तत्र कृतौ अन्वेति, धात्वर्थे एव अन्वेति तद्भवतु, परन्तु अन्योः कृतिसङ्ख्ययोः तत्र प्रथमान्तार्थे एव अन्वयः अस्ति इति कृत्वा तत्र एककार्यकारणभावकल्पना लाघवम् इत्यपि अस्ति एव इत्येवम् अपि तत्र वक्तुं शक्यते इति यदि सः ब्रूयात्, तर्हि अत्र किञ्च इत्येवं दूषणान्तरम् आरब्धम्। अत्र इदानीं भवतां कार्यकारणभावः एको न भवति, भिद्यते।
इत्येवं। किञ्च भवन्मते कालाद्यतिरिक्त आख्यातार्थनिष्ठप्रकारता निरूपित विशेषतासम्बन्धेन आख्यातपदज्ञानजन्यशाब्दबुद्धित्वावच्छिन्नं प्रति विशेषतासम्बन्धेन प्रथमान्तनामपदजन्य अन्य नामपदजन्य अन्य अविशेषणीभूत अर्थविशेषक उपस्थितित्वेन कारणता इत्येवं कार्यकारणभावः पर्यवसन्नः। भवन्मते एतादृशः कार्यकारणभावः पर्यवसन्नः अस्ति। कालाद्यतिरिक्त आख्यातार्थनिष्ठ कालः कृतो अन्वेति कदाचित् धात्वर्थे अन्वेति आदिशब्देन विधिः सः धात्वर्थे अन्वेति अतः कालः विधिः इत्येवं रूपेण ये अर्थाः अन्यत्र अनुयन्ति तान् अर्थान् त्यक्त्वा तदतिरिक्ताः ये आख्यातार्थाः कृतिः एवञ्च संख्या तादृश आख्यातार्थनिष्ठ प्रकारता निरूपित विशेषतासम्बन्धेन आख्यातपदज्ञानजन्य या शाब्दबुद्धिः या काचन शाब्दबुद्धिर्न आख्यातपदज्ञानजन्य या शाब्दबुद्धिः तादृशशाब्दबुद्धित्वावच्छिन्नं प्रति नाम शाब्दबोधः आख्यातार्थकालाद्यतिरिक्त आख्यातार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन तादृशविशेष्ये पदार्थे शाब्दबोधः आनीतः अस्ति। आख्यातपदज्ञानजन्यशाब्दबोधो नाम तादृश संख्याकृतिः इत्येतत् निष्ठप्रकारतानिरूपितविशेष्यतावान् तादृश अर्थः शाब्दबोधस्य इदानीं विषयतासम्बन्धेन आश्रयः तादृशशाब्दबुद्धित्वावच्छिन्नं प्रति विशेष्यतासम्बन्धेन प्रथमान्तनामपदं चैत्र इत्यादि नामपदं तज्जन्य या अन्य अविशेषणीभूत अर्थविशेषक उपस्थितिः नामपदजन्याया उपस्थितिः सा च पुनः उपस्थितिः कीदृशी अन्य अविशेषणीभूत अर्थविशेष्यक उपस्थितिः चैत्रस्य अन्यत्र विशेषणत्वं नास्ति इति कृत्वा अन्य अविशेषणीभूतः अर्थः शाब्दबोधे चैत्रः अन्यत्र अविशेषणीभूतः अस्ति। किमर्थं शाब्दबोधे इति उच्यते चेत् अन्य अविशेषणीभूत सर्वेऽप्यर्थाः उपस्थितौ पदार्थोपस्थितौ भासमानाः ये पदार्थाः ते अन्यत्र अविशेषणीभूताः एव भवन्ति। अतः अत्र अग्रे गत्वा शाब्दबोधे यः अन्य अविशेषणीभूतः अर्थः तादृश विशेष्यकाया उपस्थितिः तादृश उपस्थितित्वेन कारणत्वम् इत्येवं कार्यकारणभावः भवता वक्तव्यः अस्ति। तर्हि इदानीं तादृश कृतिः संख्यानिष्ठ इत्येतदुभयनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधः चैत्रादिषु वर्तते। तस्मिन्नेव चैत्रे प्रथमान्तनामपदजन्य अन्य अविशेषणीभूत अर्थविशेषक उपस्थितिः अपि विशेष्यतासम्बन्धेन अस्ति इति कृत्वा तत्र कार्यकारणभावः सुलभतया वक्तुं शक्यते। इत्येवं रीत्या नैयायिकेन कार्यकारणभावः वक्तव्यः अस्ति। न चासौ सम्भवति न पचति चैत्रः पचत्येव चैत्रः पचत्यपि चैत्रः इत्यादौ आख्यातार्थभावनायाः चैत्रे एव अन्वयप्रसङ्गेन नयर्थे अभावे एवकारार्थ व्यावृत्यैकदेशभेदे अपि शब्दार्थभूते समुच्चये वा अन्वय अनापत्तेः इत्येवम्। इति दोषः। अयं कार्यकारणभावः न सम्भवति व्यभिचारः अस्ति इत्येवं। कथं न पचति चैत्रः पचत्येव चैत्रः पचत्यपि चैत्रः इत्येवं निपातसमभिव्याहृतम् आख्यातमस्ति तत्र अन्यत्राप्यन्वयः भवति इत्येवं। प्रथमतः न पचति चैत्रः इति वाक्यं स्वीक्रियताम्। तत्र पचति पाकानुकूलकृतिः इत्यर्थः लभ्यते। धात्वर्थः कृतोऽन्वेति तस्मात् धात्वर्थानुकूला कृतिः। इयं कृतिः नयर्थे अभावे प्रतियोगितासम्बन्धेन अन्वेति। नाम आख्यातार्थः कृतिः नयर्थ अभावे प्रतियोगितासम्बन्धेन अन्वेति। तथा सति पाकानुकूलकृतिप्रतियोगिकः अभावः पाकानुकूलकृत्यभावः अयमभावः स्वरूपसम्बन्धेन चैत्रे अन्वेति। तस्मात् पाकानुकूलकृत्यभाववान् चैत्रः इत्येवं बोधो भवति। पाकानुकूलकृत्यभाववान् चैत्रः।
परन्तु आख्यातोपात्तसङ्ख्या तु चैत्रे एव अन्वयं प्राप्नोति। तर्हि कालाद्यतिरिक्त आख्यातार्थः सङ्ख्या कृतिः इत्येतदुभयनिष्ठ प्रकारतानिरूपित विशेषतासम्बन्धेन आख्यातपदज्ञानजन्य शाब्दबुद्धित्वावच्छिन्नं प्रति विशेषतासम्बन्धेन प्रथमान्तनामपदजन्य अन्य अविशेषणीभूतार्थविशेष्यकोपस्थितिर्नास्ति इति व्यभिचारः। किमर्थं तत्र आख्यातार्थकृतिनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः अभावे अस्ति। यतोहि कृतिः अभावे अन्वेति, आख्यातार्थः कृतिः अभावे अन्वेति, तस्मात् कृतिनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः अभावे अस्ति। तस्मिन् अभावे अन्य अविशेषणीभूत अर्थविशेष्यक उपस्थितिर्नास्ति। यतोहि अयम् अभावः चैत्रे अन्वयं प्राप्नोति। कृत्यभाववान् चैत्रः इत्यस्ति। किञ्च प्रथमान्तनाम्नापि तस्य अभावस्य उपस्थितिर्नास्ति इति व्यभिचारः। कार्यमस्ति कारणं नास्ति इति व्यभिचारः इति एकः अंशः। सङ्ख्या तु तत्र अत्रैव अन्वेति, तत्र सङ्ख्यायाः विषये श्रमः नास्ति, अपि तु तत्र कृतेः विषये श्रमः। द्वितीयं पचत्येव चैत्रः इत्यस्मिन् स्थलेपि तत्र एवकारः अस्ति। एवकारस्य अर्थः अस्ति अन्ययोगव्यावृत्तिः। अन्ययोगव्यावृत्तिः एवकारस्य अर्थः। इदानीं पचत्येव चैत्रः इत्येवं वाक्यमस्ति। तत्र पाकानुकूलकृतिरेव अस्ति, तां कृतिं त्यक्त्वा अन्या कृतिर्नास्ति। पचत्येव न त्वन्यत् करोति। चैत्रः पचत्येव न त्वन्यत् कार्यं करोति इत्येवं विवक्षा अस्ति। तत्काले धात्वर्थः पाकः कृतोऽन्वेति पाकानुकूला कृतिः। सा कृतिः तत्र एवकारार्थः उक्तः मया अन्ययोगव्यावृत्तिः। अन्यः नाम भेदवान् इत्यर्थः। तत्र भेदे एकदेशे भेदे भेदवान् इत्यत्र यः एकदेशः भेदः, तस्मिन् भेदे प्रतियोगितासम्बन्धेन अन्वेति। तर्हि एवं जातं पाकानुकूलकृतिप्रतियोगिकभेदवान् नाम पाकानुकूलकृतिभिन्न इत्येवम् अर्थः लब्धः। पाकानुकूलकृतिभिन्न योगः अन्ययोगः। अन्यः इत्यनेन भेदवान् इत्यर्थः। तत्र भेदे कृतेः अन्वयः पाकानुकूलकृतिभिन्न सम्बन्धः। योगः नाम सम्बन्धः। पाकानुकूलकृतिभिन्न सम्बन्धाभावः। व्यावृत्तिः नाम अभावः। पाकानुकूलकृतिप्रतियोगिकभेदवत् सम्बन्ध अभाववांश्चैत्रः इत्येवं। चैत्रः पचत्येव पाकानुकूलकृत्यतिरिक्तकृत्यभाववान् चैत्रः। पाकानुकूलकृत्यतिरिक्तकृत्यभाववान् चैत्रः इत्यर्थः प्रतीयते। पाकानुकूलकृतिः आख्यातार्थः कृतिः तद्भेदे अन्वेति चेत् कृतिप्रतियोगिकभेदवतीया अन्या कृतिः, पाकानुकूलकृतिप्रतियोगिकभेदवतीया अन्या कृतिः, तादृशकृत्यभाववान् चैत्रः। पाकानुकूलकृतिरेव अस्ति, न त्वन्या कृतिर्वर्तते इत्येवम्। अत्र तावत् एवकारार्थः यः अस्ति अन्ययोगव्यावृत्तिरूपः, तत्र एकदेशभूते भेदे कृतेः अन्वयः अस्ति। आख्यातार्थनिष्ठप्रकारतानिरूपित कृतिनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः भेदे अस्ति। तस्मिन् भेदे अन्य अविशेषणीभूतार्थविशेषकोपस्थितिर्नास्ति इति कृत्वा व्यभिचारः। अत्रापि व्यभिचारः अस्ति। सङ्ख्या तु आख्यातोपत्तसङ्ख्या तु चैत्रेव अन्वेति, तृतीयंशेव श्रमः अस्ति। तृतीयं पचत्यपि चैत्रः इति। अत्र अपि शब्दः अस्ति, समुच्चयः बुध्यते। पाकानुकूलकृतिरप्यस्ति अन्या कृतिरपि वर्तते। पाकानुकूलकृतिरप्यस्ति अन्या कृतिरपि वर्तते इति एवं वक्तव्यं भवति। तथा च कृतिसमुच्चित कृत्यन्तरवांश्चैत्रः इत्येवं तत्र अन्वयः भवति। पाकानुकूलकृतिसमुच्चित कृत्यन्तरवांश्चैत्रः इत्येवं। समुच्चयः अपि शब्दस्य अर्थः कृतेः समुच्चयः। तर्हि कृतिः समुच्चये अन्वेति। कृतिसमुच्चयविशिष्टः अन्यः कश्चित् पदार्थः तद्वांश्चैत्रः इत्येवं बोधो भवति।
अत्रापि आख्यातार्थस्य कृतेः समुच्चये अन्वयः भवति। इत्येवं समुच्चये अन्वयः दृश्यते। समुच्चयः तर्हि तादृशकालाद्यतिरिक्त आख्यातार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः कृतिनिष्ठप्रकारः इत्यादि सः शाब्दबोधः समुच्चये अस्ति। तस्मिन् समुच्चये अन्य अविशेषणीभूतार्थविशेष्यकोपस्थितिर्नास्ति, यतो हि अयं समुच्चयः चैत्रेऽन्वेति। नाम चैत्रं नाम तादृशसमुच्चयः तादृशकृतिं द्वारीकृत्य पुनश्चैत्रेऽन्वेति इत्येवमस्ति इति कृत्वा अत्रापि विभिन्नः अस्ति। अस्मिन्नपि स्थले संख्या यद्यपि चैत्रे एव अन्वेति, परन्तु कृत्यंश त्रिष्वपि स्थलेषु कृत्यंशेव श्रमः। इत्यादौ आख्यातार्थभावनायाः चैत्रे एव अन्वयप्रसङ्गेन भवता किमुक्तं, तादृश आख्यातार्थकालाद्यतिरिक्त आख्यातार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबोधः प्रथमान्तपदजन्य अन्यविशेषणीभूत अर्थे एव भवति इत्युक्तं, तदत्र न। अतः एव चैत्रे एव अन्वयः स्यात् भवदुक्तरीत्या। नयर्थे अभावे अन्वयः न स्यात् प्रथमस्थले। न पचति चैत्रः इत्यस्मिन् स्थले आख्यातार्थस्य कृतेः चैत्रेव अन्वयः स्यात्, नयर्थे अभावे अन्वयो न स्यात् प्रथमस्थले। पचत्येव चैत्रः इत्यस्मिन् स्थले एवकारार्थ अन्ययोगव्यावृत्ति एकदेश व्यावृत्तेः यः एकदेशः कः भेदः, तादृशभेदे अन्वयः न स्यात् पचत्येव चैत्रः इत्यस्मिन् स्थले। पचत्यपि चैत्रः इत्यस्मिन् स्थले तु अपिशब्दार्थभूते समुच्चये वा अन्वयः अनापत्तेः। अत्र समुच्चयेऽप्यन्वयो न स्यात् इत्येवम्। तत्र इत्यादौ इति आदिशब्दः अस्ति। तत्र आदिशब्देन स्थलान्तरमपि एवं किञ्चित् स्वीकर्तुं शक्यते। तत्र गच्छत्येव चैत्रः इत्येवं रूपेण स्थलान्तरमपि तत्र स्वीकर्तुं शक्यते। तत्रापि पुनः निपातार्थान्तरं स्वीकृत्यापि वक्तुं शक्यते इति किञ्चित् उदाहरणं स्वीकृत्य एवम् आदिशब्देन उदाहरणान्तरं स्वीकर्तुं शक्यते इति। अत्र एतेषु स्थलेषु अन्वयनस्य भवदुक्तः कार्यकरणभवः अत्र व्यभिचरितः भवति। तत्र चैत्रे सङ्ख्यान्वयेन भावनाविशेष्ये सङ्ख्यान्वयः इति नियमस्यापि व्यभिचारापत्तेश्च अयं दोषः वारयितुं शक्यते। दोषः वारयितुं शक्यते इति न क्षन्तव्यः। अन्वय अनापत्तेः इति दोषः उक्तः। तत्र कदाचित् एवं ब्रूयात्, यत्र सङ्ख्यायाः अन्वयः तत्र भावनायाः अन्वयः इति न। यत्र सङ्ख्यायाः अन्वयः तत्र भावनायाः अन्वयः इति न। विपरीतं वदामः, यत्र भावनायाः अन्वयः तत्र सङ्ख्यायाः अन्वयः इति भवतु। पूर्वं कश्चन यत्र सङ्ख्यान्वेति तत्र भावनान्वेति इति आरम्भे निरूपितं, तथा मास्तु। यतोहि अत्र सङ्ख्या चैत्रे अन्वेति, भावना तु तत्र अभावे भेदे समुच्चये च अन्वेति इति कृत्वा अनुपपत्तिरासीत्। अतः विपरीतं वदामः, यत्र भावना अन्वेति तत्र आख्यातोपात्ताय सङ्ख्यायाः अन्वयः भवतु, भावनायाः विशेष्ये सङ्ख्यायाः अन्वयः भवतु इत्येवम्। अयमपि नियमः अत्र व्यभिचरितः। एवं भवता उच्यते चेदपि व्यभिचारः। कः नियमः भवतां? सङ्ख्यायाः विशेष्ये भावनायाः अन्वयः इति वा, भावनायाः विशेष्ये सङ्ख्यायाः अन्वयः इति उभयथापि भवतां व्यभिचारः अस्ति। तत्र किमर्थं? चैत्रे सङ्ख्यान्वयेन, सङ्ख्या को अन्वयति त्रिष्वपि स्थलेषु, तत्र नाम एतेषु त्रिषु स्थलेषु सङ्ख्या तु चैत्रे एव अन्वयति, परन्तु भावनायाः तत्र अन्वयो नास्ति इति कृत्वा भावनाविशेष्यः अभावः भेदः समुच्चयः, तत्र सङ्ख्यायाः अन्वयो नास्ति इति कृत्वा अयं नियमः आनीयते चेदपि भवतां व्यभिचारः अस्त्येव इत्येवम्। एतादृशनियमस्यापि व्यभिचारः भवत्येव इत्येव। तत्र इतोपि किञ्चित् परिष्कर्तुं शक्यते। किमिति? भावनाविशेषीभूते प्रथमान्तपदोपस्थाप्यार्थे सङ्ख्यायाः अन्वयः इति वक्तुं शक्यते।
भावना यतोहि अत्र भावनाविशेष्यभूतः अभावः भेदः समुच्चयः इत्यस्ति न तु प्रथमान्तपदोपस्थाप्यः अर्थः। अतः भावनाविशेष्यभूते प्रथमान्तोपस्थाप्ये अर्थे सङ्ख्यायाः अन्वयः इति स्यात्। तादृशनियमम् उक्त्वापि किञ्चित् प्रयोजनं नास्ति यतोहि तत्र सङ्कोचः कृतः एव अस्ति। तत्र अधिकरणस्य सङ्कोचः कण्ठतः एव कृतः अस्ति तर्हि व्याप्तेः का अपेक्षा? प्रथमान्तपदोपस्थाप्ये सङ्ख्यायाः अन्वयः इत्येव उच्यतां। भावनाविशेषीभूतप्रथमान्तपदोपस्थाप्ये इत्यादि पुनः व्यर्थमेव भवति तत्। अतः तादृश नाम दोषरहिततया वक्तुं शक्यते। तथापि तथा निरूपणस्य अत्र अपेक्षैव नास्ति। तत्काले भावनाविशेष्यत्वमेव व्यर्थं भवति। भावनाविशेषीभूते प्रथमान्तपदोपस्थाप्ये इत्यादि इत्यस्मिन् स्थले प्रथमान्तपदोपस्थाप्ये इत्येव अलं भवति इत्येवम्। अतः तादृशनियमस्यापि अत्र व्यभिचारः अस्ति इति दृष्टम्। इदानीम् अयं व्यभिचारः परिहर्तुं शक्यते। न्यायस्थले कार्यकारणभावः यत्र निरूपितः तत्र आख्यातपद इत्यस्मिन् स्थले निपात असमभिव्याहृत आख्यातपदमित्येवं तावत् तत्र निरूपणीयं भवति। तत्काले वारणं कर्तुं शक्यते। कथं? कालाद्यतिरिक्त आख्यातार्थनिष्ठ कृति संख्यादिनिष्ठ प्रकारतानिरूपितविशेषतासम्बन्धेन निपात असमभि अत्र मकारः गतः असमभिव्याहृत आख्यातपदज्ञानजन्यशाब्दबुद्धित्वावच्छिन्नं प्रति इत्येवं कार्यं परिष्कर्तव्यम्। कालाद्यतिरिक्त आख्यातार्थनिष्ठ कृति संख्या प्रकारता निरूपित विशेषता संबंध इत्येवं वक्तुं शक्यते। परन्तु अयं शाब्दबोधः त्रिष्वपि स्थलेषु शाब्दबोधः कीदृशः अस्ति? निपात समभिव्याहृत आख्यातपदज्ञानजन्य एव शाब्दबोधः अस्ति। जन्यः एव शाब्दबोधः अस्ति। निपात असमभिव्याहृत आख्यातपदजन्यज्ञान ज्ञानजन्यशाब्दबोधस्तु नास्ति इति कृत्वा अयं कार्यतावच्छेदकाक्रान्तः एव न भवति। अयं शाब्दबोधः कार्यतावच्छेदकाक्रान्तः एव न भवति इति कृत्वा तत्र कारणं भवतु मा वा भवतु तत्र व्यभिचारः इति दोषः न भवति किल इत्येवम् आशङ्का। अत एव इयम् आशङ्का अत्र वार्यते। अत एव निपात असमभिव्याहृतत्वं न आख्यात इत्यस्य विशेषणम्। अत एव नाम अत्रापि पुनः व्यभिचारः भवत्येव नाम दोषः अस्त्येव। संख्यायाः चैत्रे अन्वय अनापत्तेः निपात असमभिव्याहृतत्वम् आख्यातस्य विशेषणं दत्त्वा कार्ये किञ्चित् वैलक्षण्यं सम्पाद्य कार्यतावच्छेदक कुक्षवैलक्षण्यं सम्पाद्य यदि युष्माभिः कार्यकारणभावः परिष्क्रियते त्रिषु अपि स्थलेषु यद्यपि दोषः वार्यते कार्यतावच्छेदकाक्रान्तः शाब्दबोधः यन्न भवति इति कृत्वा तत्र कारणं नास्ति चेत् इति व्यतिरेकसहचारः एव भवति, दोषो नास्ति। पूर्वं तु कार्यमासीत् कारणं नास्ति इत्युक्तम्। इदानीं कारणमपि नास्ति इति तत्र व्यभिचारः उक्तः। इदानीं व्यतिरेकसहचारः एव भवति, दोषो नास्ति इति यद्यपि उच्यते तथापि संख्याया एवम् अपि भवता न वक्तव्यं न आख्याते इत्यस्य विशेषणं। किमर्थं? संख्यायाः चैत्रे अन्वय अनापत्तेः। तर्हि कालाद्यतिरिक्त निपात असमभिव्याहृतस्थले अस्मिन् स्थले सर्वत्र निपात असमभिव्याहृतस्थले उभयोः प्रथमान्तपदोपस्थाप्य अन्वयः इत्यंशः सिद्ध्यति। निपात असमभिव्याहृतस्थले आख्यातार्थ कालाद्यतिरिक्त आख्यातार्थानां प्रथमान्तपदोपस्थाप्य अन्वयः इत्यंशः अनेन कार्यकारणभावेन सिद्ध्यति। परन्तु निपात समभिव्याहृतस्थलेपि संख्यायाः चैत्रे अन्वयः इष्यते। चैत्रे संख्यान्वयः इष्यते तन्न स्यात्। किमर्थं? निपात असमभिव्याहृतत्वम् आख्याते विशेषणं दत्तं। तर्हि निपात समभिव्याहृतस्थले न पचति चैत्रः, पचत्येव चैत्रः, पचत्यपि चैत्रः इति त्रिष्वपि स्थलेषु प्रथमान्तपदोपस्थाप्ये अर्थे आख्यातोपात्तसंख्यायाः अन्वयः इष्यते। परन्तु अयं कार्यतावच्छेदकाक्रान्तः शाब्दबोधो नास्ति इति कृत्वा तत्र चैत्रे अन्वयः न स्यात् इत्येवम् आपत्तिरस्ति।
तद्वारणार्थं पुनः एवं सम्पादयितुं शक्यते। न च उक्तकार्यकारणभावे तेन विशेषणेऽपि निपात असमभिव्याहृतस्थले सङ्ख्याभावनयोः पृथक् कार्यकारणभावमङ्गीकृत्य स्वस्वविशेष्ये अन्वयोत्पत्तिः। एवं वदामः उक्तकार्यकारणभावे नाम निपात असमभिव्याहृतस्थले तथा विशेषणं दीयते। आख्याते तथा विशेषणं यच्छामः। उक्तकार्यकारणभावे नाम कालाद्यतिरिक्त इत्यादि कार्यकारणभावे तेन विशेषणेऽपि आख्याते निपात असमभिव्याहृतत्वमिति विशेषणं यच्छामः। तथापि अत्र निपात समभिव्याहृतमिति अपेक्षते। निपात समभिव्याहृतस्थले यत्र निपातः वर्तते तत्र सङ्ख्याभावनयोः पृथक् कार्यकारणभावः स्वीक्रियते। इदानीं कालाद्यतिरिक्त आख्यातार्थनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन निपात असमभिव्याहृतपदज्ञानजन्यशाब्दबुद्धित्वावच्छिन्नं प्रति प्रथमान्तपदजन्य अन्यविशेषणीभूत अर्थविशेषकोपस्थितिः कारणमिति कार्यकारणभावः सञ्जातः। एतेषु त्रिष्वपि स्थलेषु दोषो न भवति, व्यतिरेकसहचारः एव भवति। अनन्तरं पचति, चैत्रः पचति इत्यादौ सर्वं सुस्थं, द्वयोः सङ्ख्याभावनयोः चैत्रे एव अन्वयः इति उपपादनं कर्तुं शक्यते। तथापि निपातसमभिव्याहारस्थले न पचति चैत्रः, पचत्येव चैत्रः, पचत्यपि चैत्रः इति इत्येतेषु स्थलेषु सङ्ख्याभावनयोः पृथक् पृथक् कार्यकारणभावः कल्प्यते। कथं? कालाद्यतिरिक्तसङ्ख्या नाम कालाद्यतिरिक्तत्वमिति मास्तु, आख्यातार्थसङ्ख्यानिष्ठ प्रकारतानिरूपित तत्रापि विशेषतः एवं वदामः। निपात समभिव्याहृत आख्यातार्थ सङ्ख्यानिष्ठ प्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति प्रथमान्तनामपदजन्य अन्यविशेषणीभूत अर्थविशेषकोपस्थितिः कारणम् इत्येवं वदामः। तर्हि अत्र निपातसमभिव्याहृतस्थले आख्यातोपात्तायाः सङ्ख्यायाः प्रथमान्त चैत्रे अन्वयः उपपादयितुं शक्यते। भावनाविषये अन्यथा कार्यकारणभावं कल्पयामः। निपातसमभिव्याहृत आख्यात अर्थ भावना निष्ठ प्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति निपातपदजन्योपस्थितिः कारणमिति वदामः। सर्वत्र इदानीम् अत्र नयर्थे अभावे कृतिः अन्वेति, अत्र एवकारार्थे भेदे अन्वेति, अत्र समुच्चये अन्वेति। अतः निपातसमभिव्याहृतम् आख्यातमस्ति चेत् तदर्थभावनायाः निपातार्थे एव अन्वयः भवति इत्येवं सङ्ख्याभावनयोः पृथक् कार्यकारणभावः स्वीकर्तुं शक्यते। अतः स्वस्वविशेष्ये सङ्ख्या स्वविशेष्ये चैत्रे अन्वेति, भावना स्वविशेष्ये निपातार्थे अन्वेति इत्येवम् अन्वयः उपपादयितुं शक्यते। अतः सङ्ख्यायाश्चैत्रे अन्वयः न स्यादिति यद्दूषणमुक्तं तदेवं परिहर्तुं शक्यते किल इति चेत् अनेककार्यकारणभावकल्पनापत्तेः एवं यदि उच्यते तर्हि कार्यकारणभावत्रयं स्यात् भवताम्। निपात असमभिव्याहृत आख्यातार्थ कालाद्यतिरिक्त आख्यातार्थनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति अन्यविशेषणीभूत प्रथमान्तपदजन्योपस्थितिः कारणं। निपातसमभिव्याहृत आख्यातार्थसङ्ख्यानिष्ठप्रकारतानिरूपितशाब्दबुद्धित्वावच्छिन्नं प्रति विशेषतासम्बन्धे शाब्दबुद्धित्वावच्छिन्नं प्रति प्रथमान्तपदजन्य प्रथमान्तपदज्ञानजन्य अन्यविशेषणीभूत अर्थविशेषकोपस्थितिः कारणम्। एवञ्च निपातसमभिव्याहृत आख्यातार्थभावनानिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति निपातपदजन्य अर्थोपस्थितिः कारणमित्येवं कार्यकारणभावत्रयं स्यात् इत्येवं भवतां मते श्रमः अस्ति। कार्यकारणभाव अनेके कार्यकारणभावः कल्पनीयः स्युः इति गौरवम्। अस्मन् मते तु तर्हि अस्माकम् अयं श्रमः नास्ति वा? मीमांसकानामेवं दोषो नास्ति वा इति चेत् नास्ति। एककार्यकारणभावेनैव वक्ष्यमाणरीत्या सर्वेषां भावनान्वयेन भावनायाः एव मुख्यविशेष्यत्वात् तदनापत्तिः। मीमांसकरीत्या यदि चिन्त्यते चेत् न पचति चैत्रः इत्यस्मिन् स्थले चैत्रः कृतौ अन्वेति कर्तृत्व चैत्रकर्तृका कृतिः अथवा समवेतत्व चैत्रसमवेता कृतिः इत्यपि वक्तुं शक्यते। प्रथमायाः कर्तृत्वमर्थश्चेत् चैत्रकर्तृका कृतिः, प्रथमायाः प्रातिपदिकार्थः एव अर्थश्चेत् समवेत चैत्रसमवेता कृतिः इत्येवं वक्तुं शक्यते। चैत्रः आख्यातार्थे अन्वेति,
चैत्रसमवेता कृतिः। पाकः अपि धात्वर्थः आख्यातार्थकृतौ अन्वेति। संख्या अपि कृतौ एव अन्वेति। तादृश एकत्वसमानाधिकरणा कृतिः, चैत्रसमवेता कृतिः, पाकानुकूला कृतिः, नयर्थः अभावोऽपि तादृशविशिष्टे कृतौ प्रतियोगितासम्बन्धेन अन्वेति। एवं चैत्रसमवेत एकत्वसमानाधिकरणपाकानुकूला कृतिः अभावप्रतियोगिनी इत्येवं अत्र बोधो भवति। सर्वेषां अर्थानां भावनायामेव अन्वयः अस्ति। क्वचित्येव चैत्रः इत्यस्मिन्नपि स्थले तथा चैत्रकर्त्रिकाया कृतिः चैत्रसमवेता पाकानुकूला एकत्वसमानाधिकरणाया कृतिः वर्तमानकालिकाया कृतिः सा अन्ययोगव्यवच्छिन्ना। अन्यस्मिन् तत्र कृतिः एव यत्र अन्वेति स एव भेदप्रतियोगी इति, स एव नाम तादृश तत्सजातीयः एव भेदप्रतियोगी इति स्वीक्रियते। अतः पाकानुकूल वर्तमानकालिक एकत्वसमानाधिकरण चैत्रसमवेता कृतिः कृत्यन्तरभिन्न नाम तादृश कृति नाम कृतिभिन्न कृत्यभावसम्बन्धी इत्येवं रीत्या तत्र अन्वयः वक्तव्यो भवति इति। मीमांसकानुरोधेन एवकारार्थः अपि कृतौ एव अन्वेति इति वक्तुं शक्यते, श्रमः नास्ति। तत्र पाककर्णिक इति भवतु, पाककर्णिक पाकानुकूल इति न भवति किल। पाककर्णिक कृतिभिन्न कृति असमानाधिकरण इत्येवं तत्र भवति। कृतिभिन्न कृत्यसमानाधिकरण पचत्येव पाकानुकूलकृतिरस्ति, तत् तादृशपाकानुकूलकृतिभिन्न कृतिर्नास्ति। अतः पाककर्णिक अस्तु, पाकानुकूल इति भवतु सामान्यतः। पाकानुकूल पाककर्णिका या कृतिः सा पाककृतिभिन्न कृत्यसामानाधिकरणा इत्येवं तत्र बोधो भवति। अत्रापि एवकारार्थ अन्ययोगव्यावृत्तेः कृतौ एव अन्वयः अस्ति इति कृत्वा श्रमो नास्ति। अपरं पचत्यपि चैत्रः चैत्रसमवेत पाकानुकूला अथवा पाककर्णिका एकत्वसमानाधिकरण वर्तमानकालिक समुच्चयविशिष्टा कृतिः अन्या कृत्या सह समुच्चयः। अत्रापि सर्वेषां प्रथमान्तार्थस्य कालस्य आख्यातोपात्ताया संख्यायाः धात्वर्थस्य निपातार्थस्य च इत्येतेषां सर्वेषामपि तत्र कृतौ एव अन्वेति इति कृत्वा एककार्यकारणभावः अत्र अस्त्येव अस्माकम्। अतः अस्मन्मते त्वेककार्यकारणभावेनैव वक्ष्यमाणरीत्या सर्वेषां भावनान्वयेन अग्रे सर्वेषां भावनान्वयः निरूप्यते। तद्रीत्या अत्रापि वक्तुं शक्यते इति कृत्वा भावनायाः एव मुख्यविशेष्यत्वात् तदनापत्तिः अनेककार्यकारणभावरूप कार्यकारणभावकल्पनारूपदोषः यः अस्ति, गौरवरूपदोषः यः अस्ति, सः अस्मन्मते नास्ति इत्येवमत्र निरूपणं कृतम्। तदुत्तरकाले अत्र व्याख्यानम्। आख्यातार्थभावनायाः प्रथमान्तपदोपस्थाप्ये अन्वयः इति नैयायिकमते नयादिनिपातसमभिव्याहारे व्यभिचारं दर्शयति किञ्च भवन्मते इति। आख्यातार्थभावनायाः प्रथमान्तपदोपस्थाप्य अन्वयः इति सामान्यतः नैयायिकानाम् अभिप्रायः। तत्र नयादिनिपातसमभिव्याहारे नै एवकारः एव अपि इत्यादि निपातसमभिव्याहारे व्यभिचारः अस्ति इति प्रदर्श्यते किञ्चेत्यनेन। तन्मतसिद्धकार्यकारणभावं दर्शयति कालाद्यतिरिक्तेति। कालाद्यतिरिक्त इति एतावत्पर्यन्तं पर्यवसन्नः इति पर्यन्तं नैयायिकाभिप्रेतः कार्यकारणभावः दर्शितः। न च इति नहि, न चासौ सम्भवति इत्यस्य नहि असौ अयं न सम्भवति। न पचति चैत्रः इति अत्र आख्यातार्थकृतेः नयर्थे अन्वयस्वीकारात् निरुक्तकार्यकारणभावे व्यभिचारः। न पचति चैत्रः अत्र कृतेः अभावे अन्वयः, पाकानुकूलकृत्यभावांश्चैत्रः इति बोधः। आख्यातार्थकृतेः नयर्थे अभावे अन्वयः स्वीक्रियते, निरुक्तकार्यकारणभावे व्यभिचारः अस्ति। तत्र प्रथमान्तपद कारणं नास्ति, कार्यं यत्र अभावे वर्तते, शाब्दबोधः अभावे आनीतः, तत्र प्रथमान्तपद नाम अन्य अविशेषणीभूत अर्थोपस्थितिः नास्ति, विशेषतासम्बन्धेन नास्ति इति व्यभिचारः। अन्वयप्रसङ्गेन तदुक्तकार्यकारणभाववशेन चैत्रे एव अन्वयप्रसङ्गेन इत्येवम् अस्ति। तादृशकार्यकारणभावानुसारेण भवता अत्रैव अन्वयः वक्तव्यः।
तद्वशात् इत्येवम्। एकदेशभेदे इति अन्ययोगव्यावृत्तिः एवकारार्थः इत्याशयेन इदम्। तत्र अन्ययोगव्यावृत्तिः एवकारार्थः तत्र एकदेशः भेदः यतोहि अन्यत् नाम भेदवान् इत्यर्थः भेदवत् इत्यर्थः तत्र भेदे अन्वयः। समुच्चये वा समुच्चये च इति तत्र अभिशब्दार्थभूते समुच्चये वा अन्वयनापत्तिः तत्र वा इति चकार चार्थे अस्ति समुच्चयार्थे समुच्चये च अन्वयः न स्यात् नयर्थे अभावे अन्वयः न स्यात् एवम् एकदेशभेदे अन्वयः न स्यात् अपि च समुच्चये च अन्वयः न स्यात् इत्येवं चकारार्थे सः योजनीयः अनन्वयापत्तेरिति अन्वयनापत्तेः अनन्वयापत्तेः एक एव अर्थः चैत्रस्यैव प्रथमान्तपदोपस्थाप्यत्वात् तत्रैव भावनान्वयः स्यात् अभावादीनां निपात उपस्थाप्यत्वेन प्रथमान्तोपस्थाप्यत्वाभावात् तत्र तदनापत्तिरित्याशयः किमर्थम् अन्वयः न स्यात् इत्यत्र हेतुरुक्तः चैत्रः एव प्रथमान्तपदोपस्थाप्यः अस्ति तत्रैव अन्वयः स्यात् अभावादीनाम् अभावः भेदो वा समुच्चयो वा नयादिनिपातोपस्थाप्यः अस्ति प्रथमान्तोपदोपस्थाप्यो नास्ति इति कृत्वा तत्र अन्वयः न स्यात् नियमान्तरस्यापि व्यभिचारः इत्याह तत्र चैत्रे सङ्ख्यान्वयेन इति नियमान्तरं यदुच्यते यत्र सङ्ख्यान्वयः नयादिसमभिव्याहृतवाक्ये इत्यर्थः तत्र नाम नयादिसमभिव्याहृतवाक्ये नियमान्तरं यत्र भावना अन्वयति तत्रैव सङ्ख्यायाः अन्वयति नियमः अनन्तरं तस्यापि व्यभिचारः अस्ति व्यभिचारापत्तेश्चेति भावना अनन्वयिनि चैत्रादौ सङ्ख्यायाः अन्वयः अस्ति भावनाविशेष्ये सङ्ख्या यत्र भावना अन्वेति तत्रैव सङ्ख्यायाः अन्वयः तत्र भावना क्व अन्वेति भावना अत्र नान्वेति चैत्रादौ नान्वेति तत्र सङ्ख्यायाः अन्वयः अस्ति यत्र सङ्ख्यायाः अन्वयः अस्ति तत्र भावनायाः अन्वयः नास्ति यत्र भावनायाः अन्वयः अस्ति तत्र सङ्ख्यायाः अन्वयो नास्ति एवं सर्वांशे व्यभिचारः अस्ति एवं सङ्ख्याविशेष्ये भावनान्वयः इति नियमस्यापि व्यभिचारः अयं नियमः प्रथमतः उक्तः सङ्ख्याविशेष्ये कर्तरि भावनायाः अनन्वयात् व्यभिचारः स्पष्टः एव अत एव वक्ष्यमाणदोषादेव अत एव निपात असमभिव्याहृतत्वं चैत्रे अन्वयः न स्यात् सङ्ख्यायाश्चैत्रे अन्वयिष्यते तन्न स्यात् अतः वक्ष्यमाणदोषादेव निपात असमभिव्याहृतत्वमिति तेन नयादिसमभिव्याहारे उक्तकार्यकरणभावस्य न व्यभिचार इति भावः निपात असमभिव्याहृतत्वमिति दीयते न पचति चैत्रः पचत्येव चैत्रः पचत्यपि चैत्रः इत्येतेषु त्रिषु स्थलेषु नै समभिव्याहारः एव अस्ति इति कृत्वा शाब्दबोधः कार्यतावच्छेदक आक्रान्तः एव न भवति अतः तत्र कारणं नास्ति चेदपि श्रमः नास्ति इत्येवं व्यभिचारो नास्ति इति भावः अत एव इत्यस्य आशयमाः सङ्ख्यायाः इति अत एव निपात असमभिव्याहृतत्वम् इत्यत्र अत एव तस्मादेव सङ्ख्यायाः चैत्रे अनन्वयादेव इत्येवं स्य आशयमाः सङ्ख्यायाः इति न चेति न च उक्तकार्यकारणभावे तेन विशेषणेऽपि इत्यस्ति तत्र उच्यते उक्तकार्यकारणभावे निपातसमभिव्याहृते इति आख्यातविशेषणम् इति तत्र विशेषणं पृथगिति तत्र मध्ये किञ्चित् उक्तं स्यात् द्रष्टव्यम् अस्तु सर्वांशेषमः अस्ति पृथगिति पृथक् कार्यकरणभावः कल्प्यते पृथक् कार्यकरणभावम् अङ्गीकृत्य इत्यस्ति आख्यातार्थसङ्ख्याप्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति प्रथमान्तपदजन्योपस्थितिः कारणम् आख्यातार्थसङ्ख्या इदं निपातसमभिव्याहारस्थले
निपातसमभिव्याहारस्थले पृथक् कार्यकरणं निपातसमभिव्याहृत आख्यातार्थसंख्याप्रकारकशाब्दबुद्धित्वावच्छिन्नं प्रति प्रथमान्तपदजन्योपस्थितिः कारणं निपातसमभिव्याहृत आख्यातार्थभावनाप्रकारकबोधं प्रति निपातपदजन्योपस्थितिः कारणम् इति पृथगेव कार्यकरणभावः स्वीक्रियते इति भावः एवम् एवंशः दृष्टः एव अस्ति स्वस्वविशेष्ये सङ्ख्यायाः स्वविशेष्ये प्रथमान्तार्थेऽन्वयः भावनायाः स्वविशेष्ये अभावादौ च अन्वयः निपातार्थे अन्वयः इत्येवं भवतु इति चेत् समाधत्ते अनेके इति अनेककार्यकारणभावकल्पनापत्तेः इत्येवं दोषः उक्तः एककार्यकारणभावेनैव मीमांसकमते निपातोपसर्गप्रातिपदिकातिरिक्तशब्दगम्यः यः सुपवात्तलिङ्गसङ्ख्याव्यतिरिक्तः अर्थः तत्प्रकारक शाब्दबुद्धित्वावच्छिन्नं प्रति लिङ्ग अनन्वयी भावनाविशेषतासम्बन्धेन पदजन्योपस्थितिः कारणमिति कार्यकारणभावेनैव अयं कार्यकारणभावः पूर्वं निरूपितः निपातः उपसर्गः प्रातिपदिकम् इत्येतत् शब्दत्रयं त्यक्त्वा अतिरिक्तः यः योजः शब्दः तो हि निपात उपसर्गप्रातिपदिकार्थानाम् अन्यत्रैव अन्वयः इष्यते अन्यत्रैव निपात उपसर्गयोः यत्र क्वचिदपि अन्वयः भवति निर्बन्धः नास्ति प्रातिपदिकार्थस्य तु विभक्त्यर्थे एव अन्वयः इष्यते तस्मात् तं शब्दं त्यक्त्वा अन्यः यः शब्दः तद्गम्यः तादृशशब्दस्य अर्थभूतः तत्रापि अर्थद्वयं त्यक्तव्यं सुबुपात्तलिङ्गसङ्ख्याव्यतिरिक्तः सुबुपात्तलिङ्गम् एवञ्च सङ्ख्या इत्येतद्वयं त्यक्त्वा यो यः अर्थः कारकरूपार्थः विभक्त्या लक्ष्यमाणः अन्यः कश्चिदर्थः भवति चेत् सः आख्यातेन बुध्यमानसङ्ख्या कालः विधिः उपग्रहः अनन्तरं धात्वर्थः इत्येतेषां सर्वेषामप्यर्थानाम् अत्र भावनायामेव अन्वयः इत्येवम् अतः तत्प्रकारकशाब्दबोधत्वावच्छिन्नं प्रति लिङ्ग अनन्वयी भावनाविशेषता यत्र लिङ्गसम्बन्धो नास्ति किमर्थमेवम् उच्यते इति चेत् भावना इत्युक्तं चेत् भावना इति काचिदस्ति इत्येवम् उच्यते तत्र काचित् इत्यादीनां शब्दानां भावना इति नाम प्रातिपदिकोपस्थापितभावनायामन्वयः स्यात् अतः लिङ्ग अनन्वयी भावना तद् कृता वा तद्धितेन वा अथवा अव्ययेन वा आख्यातेन वा या बुध्यते भावना सा लिङ्ग अनन्वयी लिङ्गसम्बन्धो नास्ति तादृशभावनाविशेषतासम्बन्धेन पदजन्योपस्थितिः भावनोपस्थितिः कारणमित्येवं कार्यकरणभावः अस्माकं मते अस्ति स च अव्यभिचरितः अस्ति इत्येव अतः सर्वेषां भावनान्वयेन साक्षात् परम्परया वा तत्र साक्षात् परम्परासम्बन्धेन साक्षात् वा तत्र अन्वयः अस्ति धात्वर्थः करणत्वेनान्वयते अन्येषां तत्र भेदः अन्ययोगव्यावृत्तिः इति भेदोऽप्यस्ति तत्र परम्परया अन्वयः अस्ति एव तदनापत्तिः अनेककार्यकारणभावकल्पना अनापत्तिः अस्मन्मते मीमांसकमते अतः लाघवम् इति भावः एवम् अस्मन्मते लाघवमस्ति इति अंशः द्योतितः तदुत्तरकाले निपातसमभिव्याहारभेदे अन्वयभेदोपपादनं किञ्च इति दूषणान्तरम् उच्यते तद् अग्रिमकक्षायां भवतु नमस्कारः